नमस्कार मित्रों, स्वागत है आपका हमारे भक्ति चैनल पर। प्रिय मित्रों, बृहस्पतिवार का दिन श्री हरि यानी भगवान विष्णु जी को समर्पित है। जो भी भक्त सच्चे मन से भगवान विष्णु जी की पूजा अर्चना करता है, उसके ऊपर माता लक्ष्मी और भगवान विष्णु हमेशा प्रसन्न रहते हैं। उसके जीवन का बड़े से बड़ा संकट भी पल भर में दूर कर देते हैं। तो प्रिय भक्तों, आज हम आपको भगवान विष्णु को बहुत जल्द प्रसन्न करने वाला एक ऐसा चमत्कारिक महाशक्तिशाली मंत्र सुनाने जा रहे हैं, जिसके बिना कोई अनुष्ठान संपन्न नहीं होता। नारायण जी का यह मंत्र किसी भी पूजा या अनुष्ठान में अवश्य यह बोला जाता है, जिससे उस अनुष्ठान का जातक को बहुत बड़ा फल और संपूर्ण फल प्राप्त होता है। तो मित्रों, अगर आपको यह वीडियो पसंद आए तो इस वीडियो को एक लाइक ज़रूर करें और ऐसी ही वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब कर बेल आइकन दबा दें। तो मित्रों, मंत्र कुछ इस प्रकार है। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं। शांताकारं भुजंगशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भव्यहरं सर्वलोकैकनाथं।
शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं
सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविरध्याननगण्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं पद्मानं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवेर्ध्याननगण्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजङ्गशयनं